ॐ श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अत पञ्चदशोऽध्यायः श्रीभगवानुवाच ऊर्ध्वमूलमदशखम् अश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तौ वेदतवेदवित् अदच्छोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः अदच्छमूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न ना रूपमस्येहततोपलभ्यते नान्तो न ना चादिर्न ना च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यै यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्त कामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैर्गच्छन्त्यमूढाः पदमव्ययन्तत् न तद्भाषयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्दाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनसष्टानींद्रििया प्रकृतिस्थानी कर्षति शरीरद्वाच्चाप्युत्क्रामती गृहीता श्याति वागंध नि वाशयात श्रोत्रंचुस्पर्शन रसन घ्रनमे चिष्ठा मन विषयानुपेवते उत्क्रामन्तं स्थितौ वापि भुजानौ वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यत्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः यदादित्यगतं ते यो जगद्भाषयतेऽखिलं यच्चन्द्रमसि यच्च अग्नौ तत्तेजो विद्धिमामकं गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधीः सर्वास् सोमो भूत्वा रसात्मकः अहौ वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नै चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तस्मृतिज्ञानमपोहनैं च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहं द्वाविमौ पुरुषौ लोके क्षरसाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहुतः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः यस्मात्क्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमः यो मामेवमसम्मूढो जानाति पुरुषोत्तमं स सर्वविद्भजति माम् सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नग एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यच्छ भारत तत्सदिति श्रीमद्भगवद्गीतासु उपनिष्त्सु ब्रह्म विद्यायोग्रे श्रीकृष्णाजुन नाम पुरशोत्तम पंचदशोध्याय ओम श्रीकृष्णर्पणमस्तु जय श्रीकृष्ण मैम